शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्वरदवक्त्राद्याः पारिषद्याः परश्शतं विघ्नौ निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वतः युधिष्ठिरश्चान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कवर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किञ्च मन्मुच्यते चिन्तुर्जन्मसंसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभन्देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं धियायन् स्तुवन्नमस्यं च यजमानस्तमेव च। अनाथनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्त्यवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेर्चेन्नरः सदा। परमञ्जो महत्तेजः परमञ्जो महत्तपः परमञ्जो महद्ब्रह्म परमञ्जः परायणं पवित्राणां पवित्रञ्जो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्यजः पिता। यतः सर्वाणि भूतानि भवन्ति आदियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गुम्नानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतले। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप्तधा देवो भगवान् देवकीसुतः अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयन्तस्य गान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यां तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजं देवकीनन्दनस्रष्टेति जगतिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खभुर्नन्दके चक्रेदकीलकं शार्ङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुः प्रीत्यर्थे सहस्रनामजपे विनियोगः। ध्यानं क्षीरोधन्वत्प्रदेशेषु च मणिविलसस्यैकदेवोक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैर्दभ्रैरुपरि विरचितैर्मुक्तबीजूरवर्णैः आनन्दीरः पुनीजादरिणगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियतसरणलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेजमब्धिः
अन्तस्थौ यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनचतुर्णं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमस्तमस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलटोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनवं पदस्यावभाजदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गतवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ॐ। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषस्साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् गेटवः पुरुषोत्तमः सर्वशर्वस्यवस्थाणुर्भूताधिर्निधर्म्यजः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभो शुम्भरादित्यः पुष्कराक्षो महास्वनः अनाथिनिधनो धाता विधाता धातरुत्तमः अप्रमेयो हृदेकेटः पद्मनाभो परप्रभुः विश्वकर्मा मुनिस्त्वष्टास्तविष्टस्तविनो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदर्धनः प्रभूतस्त्रकगुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमोदराधरणः कृतघ्नः कृतरात्मवान् सुरेशः शरणौ शर्म विश्वरेताः प्रणाभवः अहः संवत्सरो व्यालः प्रत्यजः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादरच्युतः पुरुषाकपरमेगात्मा सर्वयोगविनिस्पृतः वसुर्वसुमनः सत्यः समात्मा संविदस्तमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुचरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्गविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भराजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोर्जितः अतेन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यस्तु दायोगे वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाडिप्तिर्महाद्युतिः अनिर्देश्य वपुश्रियमानमेजात्मा महादधृत महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धस्वरानन्दो गोविन्दो गोविदाम्बतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युस्सर्वदृक्सिंहा सन्धाता सन्धिमानस्थिरः अजो दुर्मर्षणस्यास्ता विसृतात्मासुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिडो निमिडस्त्रग्ने भाटस्पतरदार्धीः अग्रणीः ग्रामणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरलिलो धरणीधरः
सुप्रसादः प्रसन्नात्मा विश्वसृक् विश्वभुक् विभुः सत्कर्ता सत्कृतस्साधुर्जन्धर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टस्तिष्ठकुरुच्छुचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदस्सिद्धिसाधनः वृडाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतजागरः सुभजो दुर्धरो वाग्मे महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपस्थिति विष्टः प्रकाशनः ओजस्तेजोद्युतधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुः औषधं जगदस्तेतः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामगुरुत्कान्तः कावः कामप्रदः प्रभुः युगाचिवर्जगावर्तो नैकमायो महाजनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टस्तिष्ठेष्टश्च कण्डीरहृदो वृटः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रबद्धः प्रतिष्ठितः स्कन्दस्कन्दधरोदर्यो वरदो वाजवाहनः वासुदेवो बृहद्भानुरादिरेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलस्य दावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धनुद्धो वृद्धात्मा महाक्षोकर्णध्वजः अतरश्चरभो भीमः समयज्ञो हविर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरो रोहिणो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताजनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्तारदो ध्रुवः परर्थिः परमस्पष्टा तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेजो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुणः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वाजरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तापरस्ताणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोटो महाभोगो महाधनः अनिर्विण्णस्तपिष्टो भूधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रै क्षमः क्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुः शत्रुंसदाङ्गतिः सर्वदर्डेव मुक्तात्मा दर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुगोढः सुकृतः सुहृदः मनोहरो च तक्रोधो वेदबाहुर्विदारणः स्वापरस्वविडो व्यापी नैकात्मानैककर्मकृतो वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुर्धर्मगुर्धर्मी सदा सत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः नभस्तरेव सत्त्वस्थजिह्मो भूतमहेश्वरः आदिदेवो महादेवो देवेडो देवभूद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपो व्रतपः सोमः पुरुजित्पुरसत्तमः विनयो चेत् सत्यसन्धो दाशार्हस्तात्मदां प्रतिः जीवो विनयिता साक्षी मुकुन्दो वितविक्रमः अम्भो निधिर्नन्तात्मा महो दधिटयोऽन्तकः अजो महार्णस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दोऽनन्दनोऽनन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रतडाध्यक्षो महाशृङ्गः कृतान्तकृतो महावराहो गोविन्दस्तुडेनः करकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो चतः कृष्णो दृढः सङ्गरटनोत्सुतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः आनन्दे वनमाली हलायुधः आदित्योद्योतरादित्यः सहिष्णुर्गतसत्तमः सुधन्वाखण्डपरुषर्दारुणो द्रविणप्रदः दिवस्मुक्सर्वदृग्व्यासो वाटस्पतर्योनिजः त्रसामासामघस्तापनिर्वाणं भेटनं भिटको सन्न्यासवृक्षमुष्यान्दो निष्ठाडान्तिः परायणम्
शुभांगस्यार्तिदस्रष्टा कुमुदः कुवलेटयः गोहिता गोपधरगोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृत्सिमः श्रीवत्समक्षाः श्रीवासश्रीपतिश्रीमदाम्बरः श्रीधश्रीसश्रीनिवासश्रीनिधिश्रीविभावनः श्रीधरश्रीकरश्रेयश्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्चदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंजगः उदीर्णस्तर्वतच्चक्षुर्णीशस्याश्वतस्थनः भूषजो भूषणो भूतर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विजोदनः अनिरुद्धः प्रतरथः प्रद्युम्नो मितविक्रमः कालिणे विनिहावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेटः केटवः केटः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मवद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तर्महाजिज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तनावयः मनोजवस्तीर्थगनो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो श्रेष्ठः सन्निवासस्वियामुनः भूतावासो वासुदेवः सर्वासु निलयो निलः दर्पः दर्पदो दृप्तो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्देप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्चतारणः एको नैकस्तवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशीरजलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधामेधतो धन्यः सत्यमेधाधराधरः तेजो वृष्योत्युतधरः शर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरदक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतन्तस्तन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवस्तुन्दरस्तुन्दो रत्ननाभस्सुलोचनः अर्को वाचसनशृङ्गे जयन्तः सर्वविद्यजी सुवर्णबिन्दुरक्षोभ्यस्तर्ववागीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो प्रतवः सर्वज्ञः सर्वतोमुखः सुलभस्वमृतसिद्धश्चतुर्शत्रुजापनः न्यग्रोधवदम्बरो श्वत्थश्चाणूरान्ध्रिनिषूदनः सहस्रार्चः सप्तजह्वः सप्तयधा सप्तवाहनः अमूर्तृणघोचिन्त्यो भयगर्भयनाशिनः अणुर्बृहः कृतस्थूलो गुणभुर्निर्गुणो महान् अधृतस्मधृतस्वास्थ्यप्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी सर्वकामदः आश्रमश्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयतादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रियायः प्रियार्होर्हः प्रियकृत्प्रियतवर्धनः विहारिसकदर्जोतरसुरचरहतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हतभद्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा वर्णे लोकाधिष्ठानमद्भुतः सनाः सनातनतमः कपिलः कपिलव्यजः स्वस्तितस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरौद्रः कुण्डले चक्रे विक्रम्योर्जितराजनः शब्दादिकः शब्दटः शिशिरः शर्वरेकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वेदभयः पुण्यः श्रवणकीर्तनः उत्तारणोऽस्मृतः पुण्योऽस्वप्रणाचनः
वीरः रक्षणस्कन्दो देवनः पर्यवस्थितः अनन्तरूपो नन्दश्रीरितमञ्जुर्भयावहः चतुरश्लोकभीरात्मा विदिनो व्यादिनो दिनः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारणदयोधाता पुष्पहासः प्रजाकरः ऊर्ध्वगस्तत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणरणयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवस्वस्तरस्तारस्सविदा प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभुर्यज्ञगर्जज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्नभुर्यज्ञगुष्यमन्नमन्नाद एव च आत्मयोनिस्वयञ्जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षतीडः पापनाशनः शङ्खभुर्नन्दके चक्रे शार्ङ्गधन्वागदाधरः रथाङ्गपाणरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुधमो नमः इति वनमालीकदीशाङ्गे शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिलक्षतो वनमालीकदीशाङ्गे शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिलक्षतो वनमालीकदीशाङ्गे शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिलक्षतो श्रीवासुदेवोऽभिलक्षतो नमः इति श्रीभीष्म उवाच इतीदङ्गेर्तनेजस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यस्यापरिकीर्तनेत् नाशुभं प्राप्नुयात् किञ्चित् सौमित्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्ममर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे चाप्नुयात् प्रजां भक्तिमान्यस्ततोत्थायश्च्युतिश्चद्गतवानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोऽद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येत आपन्न आपदः दुर्गाण्ड्यतरत्याजः पुरुडः पुरुडोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयन्नैवोपजायते इमं स्तवमधेयानि श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्तिश्रीधुतिस्मृतकीर्तिभिः न क्रोधो न समात्सर्यं न लोभो नाशुभामतिः भवन्त्यकृतपुण्यानां भक्तानां पुरुडोत्तमे द्यौस्त्रिचन्द्रार्कनक्षत्राखं दिडो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षो रगराक्षतं जगद्वडे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिस्तत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः त्रुटयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेदं जगन्नारायणोद्भवं योगोज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकटः त्रीन् व्याप्य भूतात्मा भुङ्क्ते विश्वभगव्यजः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेतीच्छेत् पुरुषश्रेयः प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभमव्ययं भजन्ते ये पुष्कराक्षं न ते यान्त्यपराभवम् न ते यान्त्यपराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवान् वाच
यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयवोन्नम इति व्यास उवाच वासनात् वासुदेवस्य वासुतन्दे जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु तपोन्नम इति पार्वत्युवाच केनोपादेन रघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेत रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेत रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेत रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वराननवोन्नम इति ब्रह्म उवाच नमोऽस्मनन्दाय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारणे नमः सहस्रकोटियुगधारणे नमोन्नम इति सञ्जय उवाच यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतुर्ध्रुवाणीतर्मधर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय चतुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यज्जत् सकलं परस्मै नारायणायेति समर्पयामि।